अनुवर्तव्यम्। भारतं मम देशः, सर्वे भारतीयाः मम भ्रातरः भगिन्यः च सन्ति। मम मानसे देशस्पृहा अस्ति। समृद्धि सहितं विविधतापूर्णं तस्य संस्कृति गौरवम् अनुभवामि। अहं सदा तत्पात्रं भवितुं यत्नं करिष्यामि। अहं मम पितरौ आचार्यान् गुरुजनान् च प्रति आदरभावं धारयिष्यामि। प्रत्येकं जीवने शिष्टव्यवहारं करिष्यामि। अहं मम देशाय देशबान्धवेभ्यः च मम निष्ठां अर्पयामि। तेषां कल्याणे समृद्धौ च एव मम सुखम् अस्ति। जयतु संस्कृतम्। भारत माता की। वंदे